श्री हनुमान बडवानल स्तोत्रम् विनियोगः। ॐ अस्य श्री हनुमद बडवानल स्तोत्र महामन्त्रस्य श्रीरामचन्द्र ऋषिः श्री बडवानल हनुमान देवता मम समस्त रोग प्रशमनार्थं आयुरारोग्यैश्वर्याभिवृद्ध्यर्थं समस्त पापक्षयार्थं श्री सीतारामचन्द्र प्रीत्यर्थं हनुमद बडवानल स्तोत्र जपमहं करिष्ये। ॐ ह्रां ह्रीं ॐ नमो भगवते श्री महाहनुमते प्रकटपराक्रम सकलदिङ्मण्डलयशोवितानधवलीकृत जगत्त्रितय वज्रदेह रुद्रावतार लङ्कापुरी दहन उमा अनलमन्त्र उदधिबन्धन दशशिरः कृतान्तक सीताश्वासनवायुपुत्र अञ्जनी गर्भसम्भूत श्रीरामलक्ष्मणानन्दकर कपिसैन्यप्राकार सुग्रीवसाह्यकरण पर्वतोत्पाटन कुमारब्रह्मचारिण गम्भीरनाद सर्वपापग्रहनिवारण सर्वज्वरोच्चाटन डाकिनी विध्वंसन। ॐ ह्रां ह्रीं ॐ नमो भगवते महावीराय सर्वदुःखनिवारणाय सर्वग्रहमण्डल सर्वभूतमण्डल सर्वपिशाचमण्डलोच्चाटन भूतज्वर एकाहिकज्वर द्वयाहिकज्वर त्र्याहिकज्वर चातुर्थिकज्वर सन्तापज्वर विषमज्वर तापज्वर माहेश्वर वैष्णवज्वरान् छिन्दि छिन्दि यक्षराक्षसभूतप्रेतपिशाचान् उच्चाटय उच्चाटय। ॐ ह्रां ह्रीं ॐ नमो भगवते श्रीमहाहनुमते। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं ह्रः आं हां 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 ॐ सौं एहि एहि ॐ हं ॐ हं ॐ हं। ॐ नमो भगवते श्रीमहाहनुमते श्रवणचक्षुर्भूतानां शाकिनी डाकिनी विषमदुष्टानां सर्वविषं हर हर आकाशभुवनं भेदय भेदय क्षेदय क्षेदय मारय मारय शोषय शोषय मोहय मोहय ज्वालय ज्वालय प्रहारय प्रहारय सकलमायां भेदय भेदय। ॐ ह्रां ह्रीं ॐ नमो भगवते श्रीमहाहनुमते सर्वग्रहोच्चाटन परबलं क्षोभय क्षोभय सकलबन्धनमोक्षणं कुरु कुरु शिरः शूल गुल्मशूल सर्वशूलान् निर्मूलय निर्मूलय नागपाश अनन्तवासुकी तक्षक कर्कोटक कालियान् यक्षकुल जलगत विलगत रात्रिञ्चर दिवाचर सर्वान्निर्विषं कुरु कुरु स्वाहा। राजभय चोरभय परयन्त्र परमन्त्र परतन्त्र परविद्या छेदय छेदय स्वमन्त्र स्वयन्त्र स्वविद्यः प्रकटय प्रकटय सर्वारिष्टान्नाशय नाशय सर्वशत्रून्नाशय नाशय असाध्यं साधय साधय हुं फट् स्वाहा। ॐ ह्रां ह्रीं ॐ नमो भगवते श्रीमहाहनुमते प्रकटपराक्रम सकलदिङ्मण्डलयशोवितानधवलीकृत जगत्त्रितय वज्रदेह रुद्रावतार लङ्कापुरी दहन उमा अनलमन्त्र उदधिबन्धन दशशिरः कृतान्तक सीताश्वासनवायुपुत्र अञ्जनी गर्भसम्भूत श्रीरामलक्ष्मणानन्दकर कपिसैन्यप्राकार सुग्रीवसाह्यकरण पर्वतोत्पाटन कुमारब्रह्मचारिण गम्भीरनाद सर्वपापग्रहनिवारण सर्वज्वरोच्चाटन डाकिनी विध्वंसन। ॐ ह्रां ह्रीं ॐ नमो भगवते। महावीराय सर्वदुःखनिवारणाय सर्वग्रहमण्डल सर्वभूतमण्डल सर्वपिशाचमण्डलोच्चाटन भूतज्वर एकाहिकज्वर द्वयाहिकज्वर त्र्याहिकज्वर चातुर्थिकज्वर संतापज्वर विषमज्वर तापज्वर माहेश्वर वैष्णवज्वरान् छिन्दि छिन्दि यक्षराक्षसभूतप्रेतपिशाचान् उच्चाटय उच्चाटय। ॐ ह्रां ह्रीं ॐ नमो भगवते श्रीमहाहनुमते। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं ह्रः आं हां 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 ॐ सौं एहि एहि ॐ हं ॐ हं ॐ हं ॐ नमो भगवते श्रीमहाहनुमते। श्रवणचक्षुर्भूतानां शाकिनी डाकिनी विषमदुष्टानां सर्वविषं हर हर। आकाशभुवनं भेदय भेदय क्षेदय क्षेदय मारय मारय शोषय शोषय मोहय मोहय ज्वालय ज्वालय प्रहारय प्रहारय सकलमायां भेदय भेदय। ॐ ह्रां ह्रीं ॐ नमो भगवते श्रीमहाहनुमते। सर्वग्रहोच्चाटन परबलं क्षोभय क्षोभय सकलबन्धनमोक्षणं कुरु कुरु। शिरः शूल गुल्मशूल सर्वशूलान् निर्मूलय निर्मूलय। नागपाश अनन्तवासुकी तक्षक कर्कोटक कालियान् यक्षकुल जलगत विलगत रात्रिञ्चर दिवाचर सर्वान्निर्विषं कुरु कुरु स्वाहा। राजभय चोरभय परयन्त्र परमन्त्र परतन्त्र परविद्या छेदय छेदय। स्वमन्त्र स्वयन्त्र स्वविद्यः प्रकटय प्रकटय। सर्वारिष्टान्नाशय नाशय सर्वशत्रून्नाशय नाशय। असाध्यं साधय साधय। हुं फट् स्वाहा। ॐ ह्रां ह्रीं ॐ नमो भगवते श्रीमहाहनुमते। प्रकटपराक्रम सकलदिङ्मण्डलयशोवितानधवलीकृत जगत्त्रितय वज्रदेह रुद्रावतार लङ्कापुरी दहन उमा अनलमन्त्र उदधिबन्धन दशशिरः कृतान्तक सीताश्वासनवायुपुत्र अञ्जनी गर्भसम्भूत श्रीरामलक्ष्मणानन्दकर कपिसैन्यप्राकार सुग्रीवसाह्यकरण पर्वतोत्पाटन कुमारब्रह्मचारिण गम्भीरनाद सर्वपापग्रहनिवारण सर्वज्वरोच्चाटन डाकिनी विध्वंसन। ॐ ह्रां ह्रीं ॐ नमो भगवते महावीराय सर्वदुःखनिवारणाय सर्वग्रहमण्डल सर्वभूतमण्डल सर्वपिशाचमण्डलोच्चाटन भूतज्वर एकाहिकज्वर द्वयाहिकज्वर त्र्याहिकज्वर चातुर्थिकज्वर संतापज्वर विषमज्वर तापज्वर माहेश्वर वैष्णवज्वरान् छिन्दि छिन्दि यक्षराक्षसभूतप्रेतपिशाचान् उच्चाटय उच्चाटय। ॐ ह्रां ह्रीं ॐ नमो भगवते श्रीमहाहनुमते। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं ह्रः आं हां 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 ॐ सौं एहि एहि ॐ हं ॐ हं ॐ हं ॐ नमो भगवते श्रीमहाहनुमते। श्रवणचक्षुर्भूतानां शाकिनी डाकिनी विषमदुष्टानां सर्वविषं हर हर। आकाशभुवनं भेदय भेदय क्षेदय क्षेदय मारय मारय शोषय शोषय मोहय मोहय ज्वालय ज्वालय प्रहारय प्रहारय सकलमायां भेदय भेदय। ॐ ह्रां ह्रीं ॐ नमो भगवते श्रीमहाहनुमते सर्वग्रहोच्चाटन परबलं क्षोभय क्षोभय सकलबन्धनमोक्षणं कुरु कुरु। शिरः शूल गुल्मशूल सर्वशूलान् निर्मूलय निर्मूलय। नागपाश अनन्तवासुकी तक्षक कर्कोटक कालियान् यक्षकुल जलगत विलगत रात्रिञ्चर दिवाचर सर्वान्निर्विषं कुरु कुरु स्वाहा। राजभय चोरभय परयंत्र परमंत्र परतंत्र परविद्या छेदय छेदय। स्वमंत्र स्वयंत्र स्वविद्यः प्रकटय प्रकटय। सर्वारिष्टान्नाशय नाशय सर्वशत्रून्नाशय नाशय। असाध्यं साधय साधय। हुं फट् स्वाहा। ॐ ह्रां ह्रीं ॐ नमो भगवते श्रीमहाहनुमते प्रकटपराक्रम सकलदिङ्मण्डलयशोवितानधवलीकृत जगत्त्रितय वज्रदेहरुद्रावतारलङ्कापुरी दहन उमा अनलमन्त्र उदधिबन्धन दशशिरः कृतान्तक सीताश्वासनवायुपुत्र अञ्जनीगर्भसम्भूत श्रीरामलक्ष्मणानन्दकर कपिसैन्यप्राकार सुग्रीवसाह्यकरण पर्वतोत्पाटन कुमारब्रह्मचारिण गम्भीरनाद सर्वपापग्रहनिवारण सर्वज्वरोच्चाटन डाकिनी विध्वंसन। ॐ ह्रां ह्रीं ॐ नमो भगवते महावीराय सर्वदुःखनिवारणाय सर्वग्रहमण्डल सर्वभूतमण्डल सर्वपिशाचमण्डलोच्चाटन भूतज्वर एकाहिकज्वर द्वयाहिकज्वर त्र्याहिकज्वर चातुर्थिकज्वर सन्तापज्वर विषमज्वर तापज्वर माहेश्वर वैष्णवज्वरान् छिन्दि छिन्दि यक्षराक्षसभूतप्रेतपिशाचान् उच्चाटय उच्चाटय। ॐ ह्रां ह्रीं ॐ नमो भगवते श्रीमहाहनुमते। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं ह्रः आं हां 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 ॐ सौं एहि एहि ॐ हं ॐ हं ॐ हं। ॐ नमो भगवते श्रीमहाहनुमते श्रवणचक्षुर्भूतानां शाकिनी डाकिनी विषमदुष्टानां सर्वविषं हर हर। आकाशभुवनं भेदय भेदय क्षेदय क्षेदय मारय मारय शोषय शोषय मोहय मोहय ज्वालय ज्वालय प्रहारय प्रहारय सकलमायां भेदय भेदय। ॐ ह्रां ह्रीं ॐ नमो भगवते श्रीमहाहनुमते सर्वग्रहोच्चाटन परबलं क्षोभय क्षोभय सकलबन्धनमोक्षणं कुरु कुरु। शिरः शूल गुल्मशूल सर्वशूलान् निर्मूलय निर्मूलय। नागपाश अनन्तवासुकी तक्षक कर्कोटक कालियान् यक्षकुल जलगत विलगत रात्रिञ्चर दिवाचर सर्वान्निर्विषं कुरु कुरु स्वाहा। राजभय चोरभय परयंत्र परमंत्र परतंत्र परविद्या छेदय छेदय। स्वमंत्र स्वयंत्र स्वविद्यः प्रकटय प्रकटय। सर्वारिष्टान्नाशय नाशय सर्वशत्रून्नाशय नाशय। असाध्यं साधय साधय। हुं फट् स्वाहा। ॐ ह्रां ह्रीं ॐ नमो भगवते श्रीमहाहनुमते प्रकटपराक्रम सकलदिङ्मण्डलयशोवितानधवलीकृत जगत्त्रितय वज्रदेहरुद्रावतारलङ्कापुरी दहन उमा अनलमन्त्र उदधिबन्धन दशशिरः कृतान्तक। सीताश्वासनवायुपुत्र अञ्जनीगर्भसम्भूत श्रीरामलक्ष्मणानन्दकर कपिसैन्यप्राकार सुग्रीवसाह्यकरण पर्वतोत्पाटन कुमारब्रह्मचारिण गम्भीरनाद सर्वपापग्रहनिवारण सर्वज्वरोच्चाटन डाकिनी विध्वंसन। ॐ ह्रां ह्रीं ॐ नमो भगवते महावीराय सर्वदुःखनिवारणाय सर्वग्रहमण्डल सर्वभूतमण्डल सर्वपिशाचमण्डलोच्चाटन भूतज्वर एकाहिकज्वर द्वयाहिकज्वर त्र्याहिकज्वर चातुर्थिकज्वर सन्तापज्वर विषमज्वर तापज्वर माहेश्वर वैष्णवज्वरान् छिन्दि छिन्दि यक्षराक्षसभूतप्रेतपिशाचान् उच्चाटय उच्चाटय। ॐ ह्रां ह्रीं ॐ नमो भगवते श्रीमहाहनुमते। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं ह्रः आं हां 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 ॐ सौं एहि एहि ॐ हं ॐ हं ॐ हं। ॐ नमो भगवते श्रीमहाहनुमते श्रवणचक्षुर्भूतानां शाकिनी डाकिनी विषमदुष्टानां सर्वविषं हर हर। आकाशभुवनं भेदय भेदय क्षेदय क्षेदय मारय मारय शोषय शोषय मोहय मोहय ज्वालय ज्वालय प्रहारय प्रहारय सकलमायां भेदय भेदय। ॐ ह्रां ह्रीं ॐ नमो भगवते श्रीमहाहनुमते सर्वग्रहोच्चाटन परबलं क्षोभय क्षोभय सकलबन्धनमोक्षणं कुरु कुरु। शिरः शूल गुल्मशूल सर्वशूलान् निर्मूलय निर्मूलय नागपाश अनन्तवासुकी तक्षक कर्कोटक कालियान् यक्षकुल जलगत विलगत रात्रिञ्चर दिवाचर सर्वान्निर्विषं कुरु कुरु स्वाहा। राजभय चोरभय परयंत्र परमंत्र परतंत्र परविद्या छेदय छेदय स्वमंत्र स्वयंत्र स्वविद्यः प्रकटय प्रकटय सर्वारिष्टान्नाशय नाशय सर्वशत्रून्नाशय नाशय असाध्यं साधय साधय हुं फट् स्वाहा। ॐ ह्रां ह्रीं ॐ नमो भगवते श्रीमहाहनुमते प्रकटपराक्रम सकलदिङ्मण्डलयशोवितानधवलीकृत जगत्त्रितय वज्रदेह रुद्रावतार लङ्कापुरी दहन उमा अनलमन्त्र उदधिबन्धन दशशिरः कृतान्तक सीताश्वासनवायुपुत्र अञ्जनीगर्भसम्भूत श्रीरामलक्ष्मणानन्दकर कपिसैन्यप्राकार सुग्रीवसाह्यकरण पर्वतोत्पाटन कुमारब्रह्मचारिण गम्भीरनाद सर्वपापग्रहनिवारण सर्वज्वरोच्चाटन डाकिनी विध्वंसन। ॐ ह्रां ह्रीं ॐ नमो भगवते महावीराय सर्वदुःखनिवारणाय सर्वग्रहमण्डल सर्वभूतमण्डल सर्वपिशाचमण्डलोच्चाटन भूतज्वर एकाहिकज्वर द्वयाहिकज्वर त्र्याहिकज्वर चातुर्थिकज्वर सन्तापज्वर विषमज्वर तापज्वर माहेश्वर वैष्णवज्वरान् छिन्दि छिन्दि यक्षराक्षसभूतप्रेतपिशाचान् उच्चाटय उच्चाटय। ॐ ह्रां ह्रीं ॐ नमो भगवते श्रीमहाहनुमते। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं ह्रः आं हां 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 ॐ सौं एहि एहि ॐ हं ॐ हं ॐ हं। ॐ नमो भगवते श्रीमहाहनुमते श्रवणचक्षुर्भूतानां शाकिनी डाकिनी विषमदुष्टानां सर्वविषं हर हर। आकाशभुवनं भेदय भेदय छेदय छेदय मारय मारय शोषय शोषय मोहय मोहय ज्वालय ज्वालय प्रहारय प्रहारय सकलमायां भेदय भेदय। ॐ ह्रां ह्रीं ॐ नमो भगवते श्रीमहाहनुमते सर्वग्रहोच्चाटन परबलं क्षोभय क्षोभय सकलबन्धनमोक्षणं कुरु कुरु। शिरः शूल गुल्मशूल सर्वशूलान् निर्मूलय निर्मूलय। नागपाश अनन्तवासुकी तक्षक कर्कोटक कालियान् यक्षकुल जलगत विलगत रात्रिञ्चर दिवाचर सर्वान्निर्विषं कुरु कुरु स्वाहा। राजभय चोरभय परयंत्र परमंत्र परतंत्र परविद्या छेदय छेदय स्वमंत्र स्वयंत्र स्वविद्यः प्रकटय प्रकटय सर्वारिष्टान्नाशय नाशय सर्वशत्रून्नाशय नाशय असाध्यं साधय साधय। हुं फट् स्वाहा। ॐ ह्रां ह्रीं ॐ नमो भगवते श्रीमहाहनुमते प्रकटपराक्रम सकलदिङ्मण्डलयशोवितानधवलीकृत जगत्त्रितय वज्रदेह रुद्रावतार लङ्कापुरी दहन उमा अनलमन्त्र उदधिबन्धन दशशिरः कृतान्तक सीताश्वासनवायुपुत्र अञ्जनी गर्भसम्भूत श्रीरामलक्ष्मणानन्दकर कपिसैन्यप्राकार सुग्रीवसाह्यकरण पर्वतोत्पाटन कुमारब्रह्मचारिण गम्भीरनाद सर्वपापग्रहनिवारण सर्वज्वरोच्चाटन डाकिनी विध्वंसन। ॐ ह्रां ह्रीं ॐ नमो भगवते महावीराय सर्वदुःखनिवारणाय सर्वग्रहमण्डल सर्वभूतमण्डल सर्वपिशाचमण्डलोच्चाटन भूतज्वर एकाहिकज्वर द्वयाहिकज्वर त्र्याहिकज्वर चातुर्थिकज्वर सन्तापज्वर विषमज्वर तापज्वर माहेश्वर वैष्णवज्वरान् छिन्दि छिन्दि यक्षराक्षसभूतप्रेतपिशाचान् उच्चाटय उच्चाटय। ॐ ह्रां ह्रीं ॐ नमो भगवते श्रीमहाहनुमते। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं ह्रः आं हां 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 ॐ सौं एहि एहि ॐ हं ॐ हं ॐ हं। ॐ नमो भगवते श्रीमहाहनुमते श्रवणचक्षुर्भूतानां शाकिनी डाकिनी विषमदुष्टानां सर्वविषं हर हर। आकाशभुवनं भेदय भेदय छेदय छेदय मारय मारय शोषय शोषय मोहय मोहय ज्वालय ज्वालय प्रहारय प्रहारय सकलमायां भेदय भेदय। ॐ ह्रां ह्रीं ॐ नमो भगवते श्रीमहाहनुमते सर्वग्रहोच्चाटन परबलं क्षोभय क्षोभय सकलबन्धनमोक्षणं कुरु कुरु। शिरः शूल गुल्मशूल सर्वशूलान् निर्मूलय निर्मूलय। नागपाश अनन्तवासुकी तक्षक कर्कोटक कालियान् यक्षकुल जलगत विलगत रात्रिञ्चर दिवाचर सर्वान्निर्विषं कुरु कुरु स्वाहा। राजभय चोरभय परयंत्र परमंत्र परतंत्र परविद्या छेदय छेदय स्वमंत्र स्वयंत्र स्वविद्यः प्रकटय प्रकटय सर्वारिष्टान्नाशय नाशय। सर्वशत्रून्नाशय नाशय असाध्यं साधय साधय हुं फट् स्वाहा। ॐ ह्रां ह्रीं ॐ नमो भगवते श्रीमहाहनुमते प्रकटपराक्रम सकलदिङ्मण्डलयशोवितानधवलीकृत जगत्त्रितय वज्रदेहरुद्रावतारलङ्कापुरी दहन उमा अनलमन्त्र उदधिबन्धन दशशिरः कृतान्तक सीताश्वासनवायुपुत्र अञ्जनी गर्भसम्भूत श्रीरामलक्ष्मणानन्दकर कपिसैन्यप्राकार सुग्रीवसाह्यकरण पर्वतोत्पाटन कुमारब्रह्मचारिण गम्भीरनाद सर्वपापग्रहनिवारण सर्वज्वरोच्चाटन डाकिनी विध्वंसन। ॐ ह्रां ह्रीं ॐ नमो भगवते महावीराय सर्वदुःखनिवारणाय सर्वग्रहमण्डल सर्वभूतमण्डल सर्वपिशाचमण्डलोच्चाटन भूतज्वर एकाहिकज्वर द्वयाहिकज्वर त्र्याहिकज्वर चातुर्थिकज्वर सन्तापज्वर विषमज्वर तापज्वर माहेश्वर वैष्णवज्वरान् छिन्दि छिन्दि यक्षराक्षसभूतप्रेतपिशाचान् उच्चाटय उच्चाटय। ॐ ह्रां ह्रीं ॐ नमो भगवते श्रीमहाहनुमते। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं ह्रः आं हां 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 ॐ सौं एहि एहि ॐ हं ॐ हं ॐ हं। ॐ नमो भगवते श्रीमहाहनुमते श्रवणचक्षुर्भूतानां शाकिनी डाकिनी विषमदुष्टानां सर्वविषं हर हर आकाशभुवनं भेदय भेदय क्षेदय क्षेदय मारय मारय शोषय शोषय मोहय मोहय ज्वालय ज्वालय प्रहारय प्रहारय सकलमायां भेदय भेदय। ॐ ह्रां ह्रीं ॐ नमो भगवते श्रीमहाहनुमते सर्वग्रहोच्चाटन परबलं क्षोभय क्षोभय सकलबन्धनमोक्षणं कुरु कुरु शिरः शूल गुल्मशूल सर्वशूलान् निर्मूलय निर्मूलय नागपाश अनन्तवासुकी तक्षक कर्कोटक कालियान् यक्षकुल जलगत विलगत रात्रिञ्चर दिवाचर सर्वान्निर्विषं कुरु कुरु स्वाहा। राजभय चोरभय परयन्त्र परमन्त्र परतन्त्र परविद्या छेदय छेदय स्वमन्त्र स्वयन्त्र स्वविद्यः प्रकटय प्रकटय सर्वारिष्टान्नाशय नाशय सर्वशत्रून्नाशय नाशय असाध्यं साधय साधय हुं फट् स्वाहा। ॐ ह्रां ह्रीं ॐ नमो भगवते श्रीमहाहनुमते प्रकटपराक्रम सकलदिङ्मण्डलयशोवितानधवलीकृत जगत्त्रितय वज्रदेहरुद्रावतारलङ्कापुरी दहन उमा अनलमन्त्र उदधिबन्धन दशशिरः कृतान्तक सीताश्वासनवायुपुत्र अञ्जनी गर्भसम्भूत श्रीरामलक्ष्मणानन्दकर कपिसैन्यप्राकार सुग्रीवसाह्यकरण पर्वतोत्पाटन कुमारब्रह्मचारिण गम्भीरनाद सर्वपापग्रहनिवारण सर्वज्वरोच्चाटन डाकिनी विध्वंसन। ॐ ह्रां ह्रीं ॐ नमो भगवते महावीराय सर्वदुःखनिवारणाय सर्वग्रहमण्डल सर्वभूतमण्डल सर्वपिशाचमण्डलोच्चाटन भूतज्वर एकाहिकज्वर द्वयाहिकज्वर त्र्याहिकज्वर चातुर्थिकज्वर सन्तापज्वर विषमज्वर तापज्वर। माहेश्वर वैष्णव ज्वरान् छिन्दि छिन्दि। यक्षराक्षसभूतप्रेतपिशाचान् उच्चाटय उच्चाटय। ॐ ह्रां ह्रीं ॐ नमो भगवते श्रीमहाहनुमते। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं ह्रः आं हां हां हां। ॐ सौं एहि एहि। ॐ हं ॐ हं ॐ हं। ॐ नमो भगवते श्रीमहाहनुमते। श्रवणचक्षुर्भूतानां शाकिनी डाकिनी विषमदुष्टानां सर्वविषं हर हर। आकाशभुवनं भेदय भेदय क्षेदय क्षेदय मारय मारय शोषय शोषय मोहय मोहय ज्वालय ज्वालय प्रहारय प्रहारय सकलमायां भेदय भेदय। ॐ ह्रां ह्रीं ॐ नमो भगवते श्रीमहाहनुमते। सर्वग्रहोच्चाटन परबलं क्षोभय क्षोभय सकलबन्धनमोक्षणं कुरु कुरु। शिरः शूल गुल्मशूल सर्वशूलान् निर्मूलय निर्मूलय। नागपाश अनन्तवासुकी तक्षक कर्कोटक कालियान् यक्षकुल जलगत विलगत रात्रिञ्चर दिवाचर सर्वान्निर्विषं कुरु कुरु स्वाहा। राजभय चोरभय परयंत्र परमंत्र परतंत्र परविद्या छेदय छेदय। स्वमंत्र स्वयंत्र स्वविद्यः प्रकटय प्रकटय। सर्वारिष्टान्नाशय नाशय सर्वशत्रून्नाशय नाशय। असाध्यं साधय साधय। हुं फट् स्वाहा। ॐ ह्रां ह्रीं ॐ नमो भगवते श्रीमहाहनुमते। प्रकटपराक्रम सकलदिङ्मण्डलयशोवितानधवलीकृत जगत्त्रितय वज्रदेह रुद्रावतार लङ्कापुरी दहन उमा अनलमन्त्र उदधिबन्धन दशशिरः कृतान्तक सीताश्वासनवायुपुत्र अञ्जनी गर्भसम्भूत श्रीरामलक्ष्मणानन्दकर कपिसैन्यप्राकार सुग्रीवसाह्यकरण पर्वतोत्पाटन कुमारब्रह्मचारिण गम्भीरनाद सर्वपापग्रहनिवारण सर्वज्वरोच्चाटन डाकिनी विध्वंसन। ॐ ह्रां ह्रीं ॐ नमो भगवते महावीराय सर्वदुःखनिवारणाय सर्वग्रहमण्डल सर्वभूतमण्डल सर्वपिशाचमण्डलोच्चाटन भूतज्वर एकाहिकज्वर द्वयाहिकज्वर त्र्याहिकज्वर चातुर्थिकज्वर सन्तापज्वर विषमज्वर तापज्वर माहेश्वर वैष्णवज्वरान् छिन्दि छिन्दि। यक्षराक्षसभूतप्रेतपिशाचान् उच्चाटय उच्चाटय। ॐ ह्रां ह्रीं ॐ नमो भगवते श्रीमहाहनुमते। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं ह्रः आं हां हां हां। ॐ सौं एहि एहि। ॐ हं ॐ हं ॐ हं। ॐ नमो भगवते श्रीमहाहनुमते। श्रवणचक्षुर्भूतानां शाकिनी डाकिनी विषमदुष्टानां सर्वविषं हर हर। आकाशभुवनं भेदय भेदय क्षेदय क्षेदय मारय मारय शोषय शोषय मोहय मोहय ज्वालय ज्वालय प्रहारय प्रहारय सकलमायां भेदय भेदय। ॐ ह्रां ह्रीं ॐ नमो भगवते श्रीमहाहनुमते। सर्वग्रहोच्चाटन परबलं क्षोभय क्षोभय सकलबन्धनमोक्षणं कुरु कुरु। शिरः शूल गुल्मशूल सर्वशूलान् निर्मूलय निर्मूलय। नागपाश अनन्तवासुकी तक्षक कर्कोटक कालियान् यक्षकुल जलगत विलगत रात्रिञ्चर दिवाचर सर्वान्निर्विषं कुरु कुरु स्वाहा। राजभय चोरभय परयन्त्र परमन्त्र परतन्त्र परविद्या छेदय छेदय स्वमन्त्र स्वयन्त्र स्वविद्यः प्रकटय प्रकटय सर्वारिष्टान्नाशय नाशय सर्वशत्रून्नाशय नाशय असाध्यं साधय साधय हुं फट् स्वाहा। ॐ ह्रां ह्रीं ॐ नमो भगवते श्रीमहाहनुमते प्रकटपराक्रम सकलदिङ्मण्डलयशोवितानधवलीकृत जगत्त्रितय वज्रदेहरुद्रावतारलङ्कापुरी दहन उमा अनलमन्त्र उदधिबन्धन दशशिरः कृतान्तक सीताश्वासनवायुपुत्र अञ्जनीगर्भसम्भूत श्रीरामलक्ष्मणानन्दकर कपिसैन्यप्राकार सुग्रीवसाह्यकरण पर्वतोत्पाटन कुमारब्रह्मचारिण गम्भीरनाद सर्वपापग्रहनिवारण सर्वज्वरोच्चाटन डाकिनी विध्वंसन। ॐ ह्रां ह्रीं ॐ नमो भगवते महावीराय सर्वदुःखनिवारणाय सर्वग्रहमण्डल सर्वभूतमण्डल सर्वपिशाचमण्डलोच्चाटन भूतज्वर एकाहिकज्वर द्वयाहिकज्वर त्र्याहिकज्वर चातुर्थिकज्वर सन्तापज्वर विषमज्वर तापज्वर माहेश्वर वैष्णवज्वरान् छिन्दि छिन्दि यक्षराक्षसभूतप्रेतपिशाचान् उच्चाटय उच्चाटय। ॐ ह्रां ह्रीं ॐ नमो भगवते श्रीमहाहनुमते। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं ह्रः आं हां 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 ॐ सौं एहि एहि ॐ हं ॐ हं ॐ हं ॐ नमो भगवते श्रीमहाहनुमते श्रवणचक्षुर्भूतानां शाकिनी डाकिनी विषमदुष्टानां सर्वविषं हर हर आकाशभुवनं भेदय भेदय छेदय छेदय मारय मारय शोषय शोषय मोहय मोहय ज्वालय ज्वालय प्रहारय प्रहारय सकलमायां भेदय भेदय। ॐ ह्रां ह्रीं ॐ नमो भगवते श्रीमहाहनुमते सर्वग्रहोच्चाटन परबलं क्षोभय क्षोभय सकलबन्धनमोक्षणं कुरु कुरु शिरः शूल गुल्मशूल सर्वशूलान् निर्मूलय निर्मूलय नागपाश अनन्तवासुकी तक्षक कर्कोटक कालियान् यक्षकुल जलगत विलगत रात्रिञ्चर दिवाचर सर्वान्निर्विषं कुरु कुरु स्वाहा। राजभय चोरभय परयन्त्र परमन्त्र परतन्त्र परविद्या छेदय छेदय स्वमन्त्र स्वयन्त्र स्वविद्यः प्रकटय प्रकटय सर्वारिष्टान्नाशय नाशय सर्वशत्रून्नाशय नाशय असाध्यं साधय साधय हुं फट् स्वाहा। इति श्रीविभीषणकृतं हनुमद्बडवानलस्तोत्रं श्रीमान् हनुमानार्पणमस्तु।